श्री धन्वन्तरी स्तोत्रम् विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरं न तत्रयन्तास्य कदापि मोहम् धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीतिः सुसाध्ये विदधानमेव उपेक्षणं च सुमुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि श्री धन्वन्तरी नवकम् देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं लोकस्तदासेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् करळत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देव परेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्सासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्या सयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुजासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विषक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यम् विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरम् न तत्त्रयन्तास्य कदापि मोहम् धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गद्गदवेदविद्यां धन्वन्तरिं वैद्यवरं नमामि स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीति सुसाध्ये विदधानमेव उपेक्षणं च सुमुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि श्रीधन्वन्तरी नवकम् देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं लोकस्तदा सेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्सासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्या सयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थदरुज्जासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यं। विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरं न तत्त्रयन्तास्य कदापि मोहम्। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं सुभदं दयालुं। प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीतिः सुसाध्ये विदधानमेव। उपेक्षणं चासु मुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं। निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्रीधन्वन्तरी नवकम्। देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं। लोकस्तदा सेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं। त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु। पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुश्चासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्या सयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुजासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यं। विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरं न तत्त्रयन्तास्य कदापि मोहं। धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीतिः सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्रीधन्वन्तरी नवकं देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं लोकस्तदा सेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्सासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्या सयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुज्जासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वा दजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यम् विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरम् न तत्त्रयन्तास्य कदापि मोहम् धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं सुभदं दयालुं प्रबुद्धसाङ्गद्गदवेदविद्यां धन्वन्तरिं वैद्यवरं नमामि स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीति सुसाध्ये विदधानमेव उपेक्षणं च सुमुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्भिर्बहुविस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि श्रीधन्वन्तरी नवकम् देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं लोकस्तदा सेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्सासुरशक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भे तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्यासयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थदरुजासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यं। विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरं न तत्त्रयन्तास्य कदापि मोहम्। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं सुभदं दयालुं। प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीतिः सुसाध्ये विदधानमेव। उपेक्षणं चासु मुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं। निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्रीधन्वन्तरी नवकम्। देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं। लोकस्तदा सेवननष्टबोधः प्रपद्यते हन्तमहाविपत्तिं। त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु। पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संशैरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति। जगद्रुहुश्चासुरशक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते। नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि। विभूषमाख्यासयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुजासहस्रैर्निपीडितं विश्वमिदं कृपात्मन्। करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां। हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै। उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व। देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै। विषग्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु। नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यं। विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरं न तत्त्रयन्तास्य कदापि मोहं। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं। प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीतिः सुसाध्ये विदधानमेव। उपेक्षणं चासु मुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं। निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्रीधन्वन्तरी नवकं देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं। लोकस्तदासेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं। त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु। पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्सासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्या सयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुज्जासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यम् विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरम् न तत्त्रयन्तास्य कदापि मोहम् धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं सुभदं दयालुं प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीति सुसाध्ये विदधानमेव उपेक्षणं चासु मुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवर्जं पर्याप्य याप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहत बुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि श्री धन्वन्तरी नवकम् देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं लोकस्तदा सेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देव परेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्यासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूसमाख्यासयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुजासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यं। विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरं न तत्रयन्तास्य कदापि मोहम्। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं सुभदं दयालुं। प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीतिः सुसाध्ये विदधानमेव। उपेक्षणं चासु मुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं। निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्रीधन्वन्तरी नवकम्। देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं। लोकस्तदासेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं। त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु। पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देव परेतकल्पा। उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुश्चासुरशक्तयोन्ये। मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते। नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि। विभूषमाख्यासयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै। विशोग्रविगुत्थतरुज्जासहस्रैर्निपीडितं विश्वमिदं कृपात्मन्। करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां। हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै। उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व। देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै। विषग्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु। नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यम् विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरम् न तत्त्रयन्तास्य कदापि मोहम् धन्वन्तरिं वैद्यवरं नमामि पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं शुभदं दयालुं प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीति सुसाध्ये विदधानमेव उपेक्षणं च सुमुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात् सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि स्पर्शावगम्भिर्बहुविस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि श्रीधन्वन्तरी नवकम् देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं लोकस्तदा सेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्सासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्या सयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुजासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यं। विशिष्टरोगौषधभूतभावात् रोगव्रजाभावविधानवीरं न तत्रयन्तास्य कदापि मोहम्। धन्वन्तरिं वैद्यवरं नमामि। पीयूषपाणिं कुशलं क्रियासु धीरं निरीहं सुभदं दयालुं। प्रबुद्धसाङ्गद्गदवेदविद्यं धन्वन्तरिं वैद्यवरं नमामि। स्वस्थे सुमैत्रीं करुणां रुजार्ते प्रीतिः सुसाध्ये विदधानमेव। उपेक्षणं चासु मुमुक्षमर्ते धन्वन्तरिं वैद्यवरं नमामि। इच्छन्तमग्र्यं परमं स्वधर्मं दुःखात् प्रयत्नेन सदा तुराळं। निजात्मजानाम्येव रक्षितारं धन्वन्तरिं वैद्यवरं नमामि। भूतानुकम्पेति परो हि धर्म निश्चिन्तपथ्येन गदघ्नमस्मात्। सुसिद्धिमन्तं सुखिनं प्रशान्तं धन्वन्तरिं वैद्यवरं नमामि। पुंसां गदानां विविधे निदाने लिङ्गे सुशान्तौ च भवाप्रवृत्तौ चतुर्विधज्ञानविशेषभाजं धन्वन्तरिं वैद्यवरं नमामि। देशस्य कालस्य तनुर्गदानां द्रव्यस्य दोषस्य रसस्य चापि अशेषतत्त्वज्ञवरं प्रभावात् धन्वन्तरिं वैद्यवरं नमामि। स्पर्शावगम्भिर्बहुभिस्तु भावै शरीरजातिर्गदपीडितानाम् आयुः प्रमाणान्यवबुध्यमानं धन्वन्तरिं वैद्यवरं नमामि। असाध्यवर्जं पर्याप्ययाप्यान् साध्यामयान् सिद्ध्यसु योगसङ्घै निघन्तमव्याहतबुद्धिवेगं धन्वन्तरिं वैद्यवरं नमामि। श्रीधन्वन्तरी नवकम्। देवासुरैर्भावगणैरजस्रं प्रमथ्यमाने जनजीवताब्धौ समुद्गतं नूतनकालकूटं प्रतारकं मोहनवाहनरूपं। लोकस्तदा सेवननष्टबोध प्रपद्यते हन्तमहाविपत्तिं। त्रातुं न चेष्टेवत नीलकण्ठ स्वयं कृतानर्थकदर्थितं तं धन्वन्तरं श्रीभगवन् प्रसन्न स्वयं सन्नदेहि द्रुतमातर्बन्धु। पश्चात्त्रलोकान् विषवेगतप्तान् नितान्तरुग्रान् कर्णत्रयेऽपि केचिन्महामोहवशं प्रयाता संसेरते देवपरेतकल्पा उन्मत्तचित्ता परितो भ्रमन्ति जगद्रुहुस्यासुरसक्तयोन्ये मन्दस्मिते सुन्दरसातकुम्भ कुम्भी तथा लोलविलोचनान्ते नवाभृतं किञ्चकरे जालिक्रां समाददानो भगवन्नुपेहि विभूषमाख्या सयतावदुद्यन् मृदुस्मितार्दैर्मधुरावलोकै विशोग्रविगुत्थतरुजासहस्रैर्निपीडितं विश्वमिदं कृपात्मन् करस्तया दिव्यजलोकयासु लोकस्य दूरे कुरुदृष्टरक्तां हरे शिरापूरय हेमकुम्भ निर्यत्सुधात्वादजशुद्धरक्तै उल्लाधतालाभुसृष्टचित्तो लोकः सुमितिष्ठतु शुद्धसत्त्व देवी च सम्पद्विजयं प्रयातु मानुष्यके त्वत्करुणाकटाक्षै विसक्वरे नित्यमुपास्यमान पदाब्जधन्वन्तरिरूप विष्णु नारायणारोग्यसुखप्रदायिन्
न पूर्ववैद्याय नमोऽस्तु तुभ्यम्।